इयं आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा प्रथमं मुख्यः वार्ताः प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना सबलेन प्रोक्तं यत् भारतस्य सर्वश्रेष्ठानां युव अधिकारिणां रचनात्मक विचारे परिवर्तनाय तेषाम् आकांक्षी जनपदे नियुक्तिः भवेत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति गुजरातस्य द्विदिवसीय यात्रायां रक्षामन्त्रिणा राजनाथ सिंहेन उक्तं यत् पाकिस्तानं भारताय निरन्तरं काठिन्यम् उत्पादयति, किन्तु अस्माकं सैनिकाः तान् मुखभञ्जन पुरस्सरं उत्तरं प्रयच्छन्ति। जम्मूकश्मीरस्य दक्षिण कश्मीरे युगल सद्यः संघर्षे चत्वारः आतंकवादिनः हताः। अपि च क्रीडायां विंशति प्रतिविंशति क्रिकेट स्पर्धा श्रृंखलायाः चतुर्थायां स्पर्धायां भारतम् अद्य दक्षिण अफ्रीकां सम्मुखीकरिष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीम् अपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथा समयं प्रक्षालयन्तु, औषधमपि सावधानतापि। इदानीं वार्ताः विस्तरेण। मुख्यसचिवानां त्रिदिवसीय राष्ट्रिय सम्मेलनस्य अद्य तृतीयं अन्तिमं च दिनम् अस्ति। प्रधानमन्त्रिणः अध्यक्षतायां हिमाचल प्रदेशस्य धर्मशालायाम् आयोजिते सम्मेलने सस्यानां विविधता, अन्येषु कृषि उत्पादनेषु आत्मनिर्भरता, विद्यालयीय शिक्षायां राष्ट्रिय शिक्षानीतेः क्रियान्वयनम् इत्यादिषु विषयेषु विचारः कृतः। आकांक्षी जनपद कार्यक्रमस्य साफल्यं श्लाघयन् प्रधानमन्त्री प्रोक्तवान् प्रशासनेन भारतस्य एते प्रेरणादायकाः जनपदाः भवेयुः, एतदर्थः प्रयासः भवेत्। प्रधानमन्त्रिणा प्रोक्तं भारतस्य सर्वश्रेष्ठानां युव अधिकारिणां रचनात्मक विचारे परिवर्तनाय तेषाम् आकांक्षी जनपदे एव सन्नद्धता स्यात्। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य प्रभृति गुजरातस्य द्विदिवसीय यात्रायां गमिष्यति। मोदी श्वः पावागढ़ गिरौ श्री कालिका मातुः पुनर्विकसितस्य मन्दिरस्य शुभारम्भं करिष्यति। प्रधानमन्त्री एकविंशति सहस्र कोटि रूप्यकाणां विकास परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। सः वडोदरायां गुजरात गौरव अभियाने अपि भागं ग्रहीष्यति। प्रधानमन्त्री रेलविभागस्य 16,000 कोटितः अधिक रूप्यकाणां विभिन्नानां परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। रक्षामन्त्रिणा राजनाथ सिंहेन उक्तं पाकिस्तानं भारताय निरन्तरं काठिन्यम् उत्पादयन्ति, किन्तु अस्माकं सैनिकाः तान् मुखभञ्जन पुरस्सरम् उत्तरं प्रयच्छति। जम्मूकश्मीरस्य यात्रायाः प्रथमदिवसे बारामुला छावनी इत्यत्र रक्षामन्त्रिणा उक्तं यत् पाकिस्तानस्य आतंक आक्रमणस्य नीतिः अस्ति, किन्तु भारतीय सैनिकानां प्रत्युत्तरेण पाकिस्तानस्य हानिरेव भवति। रक्षामन्त्रिणा उक्तं भारतं कमपि देशं अतिक्रमणाय आक्रमणं न अकरोत्। जम्मूकश्मीरस्य दक्षिण कश्मीरे युगल सद्यः संघर्षे चत्वारः आतंकवादिनः हताः, एकं कुलगाम जनपदस्य कुजर क्षेत्रे, अपरं च हुगल गुंड ग्रामे अभवत्। जम्मू कश्मीरस्य उपराज्यपाल मनोज सिन्हा अमरनाथ यात्रायै अन्तर्जाल उदग्र यान आरक्षण सेवायाः सम्पुटकम् उद्घाटितवान्। पञ्च स्पर्धासु विंशति प्रतिविंशति क्रिकेट स्पर्धा श्रृंखलायां चतुर्थायां स्पर्धायां भारतम् अद्य दक्षिण अफ्रीकां सम्मुखी करिष्यति। राजकोटस्य सौराष्ट्र क्रिकेट एसोसिएशन प्रांगणे स्पर्धा सायं 7 वादनात् प्रारप्स्यते। इति वार्ताः।